ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। अस्तु, सर्वेषां कृते स्वागतम् अस्मिन् वर्गे अस्मिन् सप्तमे वर्गे सर्वेषां स्वागतम्। अद्य वयम् अस्माकं चर्चाम् अनुवर्तयामः। या चर्चा पूर्वस्यां कक्षायां प्रवृत्ता आसीत् संस्कृतव्याकरणस्य विषये प्रकृतिप्रत्ययभाव इत्यस्य विषये तस्य इदानीम् अनुवर्तनं कुर्मः। अस्तु, तस्मात् पूर्वं अस्तु, प्रथमं स्क्रीन् शेर् करोमि। अस्तु, भवन्तः द्रष्टुं शक्नुवन्ति किल? आम्। अस्तु, अत्र किञ्चित् लघु अभ्यासं वयं कुर्मः। इक्तप्रत्ययस्य विषये किञ्चित् अभ्यासं कुर्मः। अहं कानिचन वाक्यानि दर्शयामि। अत्र दृश्यते वा? वाक्यानि दृश्यन्ते? दृश्यते महोदय। आम्, दृश्यते। अस्तु, अत्र किं करणीयम् इत्युक्ते इक्तप्रत्ययस्य दृष्ट्या फ्रॉम द पॉइंट ऑफ व्यू ऑफ द इक्तप्रत्ययः कर्तरिप्रयोगः वा कर्मणिप्रयोगः वा इति वक्तव्यम्। अपि च वाक्यस्य दृष्ट्या एकनिमिषम्। अभवत्। एकनिमिषम्। वाक्यस्य दृष्ट्या कर्तरिप्रयोगः वा कर्मणिप्रयोगः वा इत्यपि वक्तव्यम्। क्षम्यताम्, अत्र वाक्ये सम्पूर्णे वाक्ये। अस्तु, अत्र स्थूलाक्षरेण लिखिताः शब्दाः इक्तप्रत्ययान्ताः सन्ति। अस्तु, अहं वदामि, सः वा सा एव कृपया वदतु। अस्तु, प्रथमं जनेव जी, भवान् अद्य आरम्भं करोतु। प्रथमं वाक्यं पठतु, उत्तरमपि ददातु। बालकेन विद्यालयः गतः। कर्मणि वाक्यं। वाक्यं कर्मणि। इक्तप्रत्ययस्य प्रयोगः कर्तरि वा कर्मणि वा? विद्यालयः गतः। गतः विद्यालयः। कर्मणि एव। कर्मणि। किमर्थम्? I used to put it in what is that? Prathama vibhakti, samvidyalayam. So विद्यालयः एव पुल्लिङ्गशब्दः एव। No, if I put it in, this is karmani. अस्तु, if I convert it into a kartari, balakaha vidyalayam gata, right? So vidyalayam is karma. अत्र न विद्यालयः is receiving the effect of this
ऑपरेशन गतः इत्यस्य विशेष्यमस्ति विद्यालयः विद्यालयः is not going विद्यालयः is gone to it is receiving the गतः अतः कर्मणि इक्त प्रयोगः अस्तु एतत् स्पष्टं वा सर्वे अवगच्छन्ति वा अथवा प्रश्नाः सन्ति वा अत्र पश्यन्तु बालकः न गच्छति अस्तु बालकः गच्छति परन्तु the school is being gone to अत्र बालकः नास्ति चेदपि वाक्यस्य अर्थः अस्ति विद्यालयः गतः इत्युक्ते the school is gone to केन इति न उक्तम् अत्र विद्यालयः गतः the गतः is describing the karma of the action the recipient of the action अतः कर्मणि युक्त इति वक्तुं शक्नुमः अवगतम् so गतः क्रियापदं किं गतः और विद्यालयं गतः कः गतः what is gone to तथा प्रश्नः महोदय एकः सन्देहः भवान् पूर्वम् उक्तवान् गत्मर्थकः धातु कर्तरिप्रयोगे एव भवति न कर्तरिप्रयोगे एव भवति इति न मास्तु कर्तरि अपि भवितुम् अर्हति अपि भवति अस्तु अत्र नास्ति अत्र बाल अस्तु अग्रिमेषु वाक्येषु तत् आगच्छति अस्तु one doubt this suppose if it is only vidyalaya gatah karmani prayogah va kartari prayogah vakya va वाक्यमपि कर्मणि प्रयोगे एव विद्यालयः गतः कर्मणि एव because the vidyalaya is not doing the action अत्र मोबैल् विद्यालयः अपि अस्ति किल महोदय किं मोबैल् विद्यालयः अपि अस्ति किल किमपि व्यान् मध्ये स्थित्वा पाठयन्ति किल आम् तर्हि विद्यालयः एव गतः स्कूल् इस् मूविङ्ग् तर्हि तस्मिन् सन्दर्भे आम् कर्तरिप्रयोगः अस्तु इदानीं प्रिया महोदय भवती एव एतत् करोतु यतः भवती प्रश्नं पृष्टवती द्वितीयं वाक्यं कृपया पठतु आम् विद्यालयं गतेन बालकेन पाठः पठ्यते अहं न जानामि महोदय किञ्चित् क्लेशः अस्ति परन्तु प्रथमं वाक्यस्य अर्थः कः गतेन बालकेन पाठः पठ्यते विद्यालयं गतेन बालकेन पाठः पठ्यते अत्र द्वौ अस्ति अस्तु गतेन बालकेन अत्र कर्तरिप्रयोगे अस्ति कर्तरि इक्त प्रयोगस्य दृष्ट्या कर्तरिप्रयोगः वाक्ये कर्मणि प्रयोग एव उत्तमम् वाक्ये कर्मणि अत्र पठ्यते इति अस्ति गतेन बालकेन इति द्वितीया विभक्तौ अस्ति पाठः इति प्रथमा विभक्तौ अस्ति पाठः एव कर्म अतः कर्मणि प्रयोगः वाक्यस्य दृष्ट्या कर्मणि प्रयोगः परन्तु इक्तप्रत्ययस्य विषये पश्यामः चेत् गतेन बालकेन अत्र बालकः गतः द गतेन describes the balakena who is doing the action of gata balakah eva gacchati atah kartari ikta prayogah atra vidyalayam
एवमपि एतत् वक्तुं शक्नुमः विद्यालयं बालकः विद्यालयं गतः. The gataha will still be describing the balakaha. Etat eva etam bhagam eva evam vayam vaktum shaknumah. Not the entire sentence. Balakaha vidyalayam gataha. So the gataha is describing the balakaha who is the doer of the gataha action. Therefore it is kartari ikta in gatyartaka sense. Gatyarthe. एवं स्पष्टम्? आं महोदय स्पष्टम्. अस्तु उत्तमम्. इदानीम् अनुराधा महोदय भवती तृतीयं वाक्यं करोति वा? बालकेन गतम्. अत्र कर्म नास्ति. कर्म नास्ति. अतः गतं नपुंसकलिङ्गम् एकवचनम्. उत्तमम् उत्तमम्. कर्मणि प्रयोगवाक्यः परन्तु बालकः फलं न प्राप्नोति. सम्यक्. अत्र किमपि वयं वक्तुं न शक्नुमः. there is no object. It is not describing the object or the subject. अत्र प्रायः कर्मणि इति वक्तुं शक्यते, परन्तु it does not describe any subject or object. Atah we cannot say. People will traditionally refer to this as karmani because the gatam, if there is some other thing, then it will refer to that some other object only. Atah karmani iti vaktum shakyate, parantu chinta nasti. This is the non-adjectival usage of ikta. I'm sorry, karma. It is karmani because why is it karmani? Because if there is an object here, balakena, something, then this gatam will describe that object only, not the balaka or not the doer of the object action. परन्तु अस्तु कथमपि वक्तुं शक्नुमः. इदानीं भाग्या महोदय भवती चतुर्थं वाक्यं करोतु. गृहम् आगतः बालकः खादति. वाक्ये कर्तरि प्रयोगः अस्ति. आगतः बालकः खादति. कर्तरि इक्त अपि. कर्तरि इक्त कर्तरि वाक्ये. उत्तमम्. अत्र गत्यर्थे आगतः. अस्तु, प्रश्नाः सन्ति वा? आगतः इति बालकः इत्यस्य विशेषणं. बालकः एव आगच्छति, अतः कर्तरि युक्तप्रयोगः. अस्तु, मोहिनी महोदय भवती अन्तिमं वाक्यं करोतु कृपया. पठितं पुस्तकं पठति. वाक्यप्रयोग कर्तरि इक्त प्रत्यय पठितं पुस्तकं कर्तरि ओन्ली. कर्तरि वा? किमर्थं कर्तरि? पठितं पुस्तकं पठति. The book which is read is falling, right? So is it the recipient of action? Is pustakam the recipient of the pat action? Pustakam patati. Pustakam is the it falls. It is like it is falling on its like. That vakye kartari prayogaha. Now leave off this patati. Just concentrate on patitam pustakam. Patitam. Shamyata. It is a patitam pustakam. Patitam pustakam means it was read. So read by somebody. So it is recipient. Yes, it is recipient. So karmani. Karmani ikta prayogaha. Spashtam?
पठितं केनापि पठितं छात्रेण अथवा बालकेन केनापि I was पठितं interpreting as patitam. That's why I think I got confused. I misread it. पठितं the book read by someone false, the read book false इति आङ्ग्लभाषायां तु विचित्रं श्रूयते, sounds weird, परन्तु एकः प्रश्नः, बालकेन पठितं पुस्तकं पतति, तत्र पठितं पुस्तकं कर्मणि उत्पीठिकायां स्थितं पुस्तकं पतति। बालकेन पठितं पुस्तकं पतति इति सम्यक् नास्ति किल, तत्र वाक्यं सम्यक् नास्ति। किमर्थं पठ्यते पतति बालकेन सम्यक् एव किल, बालकेन पठितं पुस्तकं पठितं, तत् पुस्तकं पतति। ओ अस्तु अस्तु समीचीनम्। द्वितीयवाक्यम् उत्पीठिकायां स्थितं पुस्तकं पतति। एकनिमिषम् तत्र कर्तरि कः, पुस्तकम् एव कर्तरि समानम् सदृशं मन्ये। सम्यक्, तत्र कर्तरि अपि कर्तरि पुस्तकं स्थितं, पुस्तकं तिष्ठति गत्यर्थे अथवा किम् अकर्मक किल, अकर्मक कर्म स्थितं अहं तिष्ठामि, तत्र कर्म नास्ति किल, अकर्मक धातुः स्थितं पुस्तकम् एवम्। अस्तु, अत्र प्रश्नाः सन्ति वा? उत्तमप्रश्नः। अहं भवन्तः गणे you would have seen the question by Bhagya Mahodaya. I have sent an email. Whatever the teacher says, I will relay it on the group. Thank you. इत्युक्ते व्याकरण दृष्ट्या कथं वयं वदामः, grammatically when do we tell kartari karmani and what does it really mean, because here each individual word may have a passive or an active connotation. So when we say kartari prayoga, karmani prayoga, should we refer to a particular portion of the sentence, should we refer to entire sentence? इति प्रश्नः आसीत्, अहं पृष्टवान्, तस्य उत्तरम् अहं वदामि, because I am not sure from the grammatical point how you say this. इदानीम् अहं तदपि दर्शयामि। किम् आसीत्, अष्टाध्याय्यामेव किल, अष्टाध्याय्यां सूत्रपाठे वयं तत् सूत्रं दृष्टवन्तः। कुत्र आसीत्? ओ एतत् अत्र कर्तरि इति सूत्रे अस्ति. So when it says kartari, it is referring to the usage of ikta in that sentence specifically. So I will clarify this later. अस्तु, इदानीं वयं गतकक्षायां यत् पठितवन्तः तस्य अनुवर्तनं कुर्मः। गतकक्षायां वयं चर्चितवन्तः, अत्र बहवः शब्दाः सन्ति ये व्याकरणे
तेषां विशिष्टः अर्थः अस्ति स्पेशल् मीनिङ्ग् इन् व्याकरण अत्र वयं दृष्टवन्तः वृद्धिः गुणः धातुः प्रातिपदिकं एते शब्दाः लौकिके संस्कृते अपि तेषाम् अर्थः भवेयुः परन्तु समानः अर्थः वा भिन्नः अर्थः वा अनर्थः वा अपि भवेयुः so they may be used in the spoken language in a completely different sense but they have very specific meanings in vyakarana all of these terms अतः अग्रिमं पाठं अस्तु भागं गच्छामः प्रकृतिप्रत्ययभावः प्रकृतिप्रत्ययभावः अष्टाध्याय्यां कति सूत्राणि सन्ति इति भवन्तः स्मरन्ति वा 4000 something अस्तु उपचतुस्सहस्रं सूत्राणि सन्ति वृद्धिरादे चदेन् गुणः इति आरभ्य इति अन्तिमं सूत्रमस्ति तत्र उपचतुस्सहस्रं सूत्राणि सन्ति but what are the basic concepts Maharshi Panini has used to develop these sutras one such foundational आधारभूतं विषयमस्ति प्रकृतिप्रत्ययभावः तस्य कः अर्थः इत्युक्ते कोऽपि वक्तुं शक्नोति वा प्रकृतिप्रत्ययभावः इत्यस्य कः अर्थः As far as I know, prakriti is the noun part, pratyaya is the suffix added. So like to the pratipadikam, if we add it, then it makes a pada. अस्तु एकनिमिषम् प्रकृति अस्तु प्रकृति भवति वदति किं प्रातिपदिकं It could be noun or it could be a verb, kriya also. And then we add a suffix. अस्तु अस्तु प्रकृति आम् आम् प्रकृतिः इत्युक्ते मूलभूतरूपम् इति चिन्तयन्तु द रूट् फार्म् तस्मात् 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 इत्युक्ते तस्य अन्ते प्रत्ययः योज्यते so there is a root word to which you add suffixes and this is how you generate words evam संस्कृते शब्दाः उत्पन्नाः भवन्ति this process of derivation व्युत्पत्तिः इति उच्यते derivation व्युत्पत्तिः अस्तु प्रकृतिः तस्मात् प्रत्ययः योज्यते it gives something अस्तु भवन्तः पूर्वं प्रायः जानन्ति प्रकृतिः द्विधा भवति संस्कृते प्रकृतिः द्विधा इत्युक्ते द्विविधं न प्रकृतिः प्रकृतिः द्विधा प्रकारौ कौ what are the two types of prakriti Subanta and Tiganta na verb and pratipadikam and dhatu pratipadikam dhatu उत्तमम् अत्र किमपि वाक्यं स्वीकुर्मः वाक्ये शब्दाः द्विविधाः
उन्नतः रामः वनं गच्छति इत्यत्र पश्यामः चेत् अत्र यत् वयं जानीमः क्रियापदम् इति एकम् अस्ति अन्यत् सर्वं यत् क्रियापदं नास्ति अन्यत् सर्वं नामपदम् इति वदामः तत् अग्रे पश्यामः नामपदम् इति वदामः अत्र क्रिया अपि च नामपदं यत् स्थूलाक्षरैः न लिखितं तत् नामपदम् अव्ययानि नामपदं वा आमाम् अव्ययानि नामपदानि सन्ति यत् किमपि क्रियापदं नास्ति तद् नामपदम् अत्र बालकेन गतम् इत्यत्र गतम् इत्यपि नामपदमेव बालकेन गतम् अस्ति आसीत् तथा एव क्रियापदं परन्तु क्रियापदम् अत्र अध्याह्रियते इदानीं नामपदं तस्यापि from the point of view of syntax there are a few types. There is विशेषणम् अत्र उन्नतः इत्युक्ते विशेषणम् adjective रामः इत्युक्ते विशेष्यं डाउन् अपि च वेगेन गच्छति इति चिन्तयामः वेगेन इत्युक्ते क्रियाविशेषणम् adverb इति वदामः. These are the different types of namapadam. You can have avyaya but avyaya is a different concept. Tatra ma bhavatu. Idanim क्षम्यतां प्रकृतिः द्विधा इति उक्तवान् प्रातिपदिकं धातु इदानीं प्रातिपदिकं तस्य धर्माः सन्ति धर्माः इत्युक्ते प्रापर्टीस् प्रातिपदिकस्य लघु प्रश्नः धातु वा धातुः वा धातुः अस्तु अस्तु इदानीं तत् मास्तु अग्रे किञ्चित् अग्रे पश्यामः प्रातिपदिकं प्रत्ययः एतद् प्रकृतिः वयं जानीमः प्रातिपदिकम् इति प्रकृतिः धातुः इति प्रकृतिः एव प्रातिपदिकं प्लस् प्रत्ययः किं ददाति अस्तु नामपदम् इति इदानीं वदामः सुबन्तम् इत्युक्ते सुप् प्रत्ययानां योजनेन अस्तु परन्तु अन्ते तदेव भवतु अस्तु धातुः प्लस् प्रत्ययः किं ददाति क्रियापदम् अस्तु अत्र वाक्ये वयं अस्तु एतद् सम्यक् नास्ति वस्तुतः पदम् इति अस्तु अहं कथं वदामि अस्तु एवमपि वक्तुं न शक्नुमः एकनिमिषम् अस्तु इदानीं चिन्तयन्तु प्रातिपदिकात् प्रत्ययः योज्यते चेत् किमपि लभ्यते तथा धातुना प्रत्ययः योज्यते चेत् किमपि लभ्यते इति चिन्तयन्तु इदानीं किं कुर्मः पुनः प्रकृतिः इति वक्तुं शक्नुमः किल पुनः प्रकृतिः इति वक्तुं शक्नुमः परन्तु
it depends on which kind of pratyaya. प्रत्ययः इदानीं तदेव वयं पश्यामः. प्रकृतिः नाम किं वयं दृष्टवन्तः. प्रकृतिः नाम धातुः प्रातिपदिकं. नौ मूलरूपम् इति वक्तुं शक्यते. मूलरूपं मूलभूतरूपम् इति वक्तुं शक्यते प्रकृतिः. अस्तु. नौ द arrangement of Sanskritam grammar is unique in that the different classes of words can be derived from one another using specific kinds of pratyayas. इदानीं वयं तत् पश्यामः. धातुः इति वयं जानीमः, प्रातिपदिकम् इति वयं जानीमः. अस्तु, अहम् एकं वक्तुम् इच्छामि. एतस्मात् पूर्वं, बिफोर् वी डिस्कस् दिस्, इदानीं क्रियापदम् इति वयं स्वीकुर्मः चेत् तस्य धर्मः इत्युक्ते प्रापर्टीस् के सन्ति. क्रियापदम् इत्युक्ते तस्य प्रापर्टीस् के इति प्रश्नः. प्रथमं क्रियापदं, तदनन्तरं वयं नामपदं स्वीकुर्मः. लकारः वचनं, लकारः वचनं, लकारः कालम् अथवा किं, लकारः कालः अथवा भावः दर्शयति. वचनम् अपि च कर्ता अपि सूचयति. पुरुषः उत्तम मध्यम सम्यक्. इदानीं कर्तरि वा कर्मणि वा प्रयोगः. अस्तु, तत् अस्तु, that is another property. इदानीं तत् मास्तु. अहम् एवं वदामि. इदानीं पठति इति अस्ति. अन्ते यदि कर्तरि वा कर्मणि वा भवतु, अन्ते लकारः एकः एव. पठ्यते अपि लट् लकारः, पठति अपि लट् लकारः. तथा इदानीं चिन्तयन्तु. पठति इति स्वीकुर्मः चेत् लकारः कः? लट् लकारः. वचनं किम्? एकवचनं. प्रथमपुरुषः. एवं लट् लकार एकः प्रथमः. तस्य क्रियापदस्य अन्यः अपि प्रापर्टी अस्ति. तस्य प्रकृतिः का इति. प्रकृतिः धातुः. प्रकृतिः धातुः. अस्य धातुः पट् इति वदामः. नामपदं, तस्य के गुणाः अथवा धर्माः? लिंगम विभक्ति लिंगम विभक्ति वचनम. लिंगम विभक्ति प्रातिपदिकं तस्य किम्? अकारान्त वा इकारान्त वा वयं तेन ज्ञातुं शक्नुमः. इदानीं रामः, तस्य विवरणं किम्? पुल्लिंग प्रथमा विभक्ति एकवचनं राम प्रातिपदिकम्. एकवचनं राम इति प्रातिपदिकम्. वचनम् इति अत्र स्थापयामि. प्रत्यावृत्तिं कृत्वा तत्र स्थापयामि. अस्तु, एवं
एतद्वयं जानीमः क्रियापदम् इत्यस्य गुणाः लकारः वचनं पुरुषः तस्य प्रकृतिः धातुः अस्ति तथैव नामपदं तस्य लिङ्गं वचनं विभक्तिः अस्ति प्रातिपदिकमपि तस्य प्रातिपदिकं तस्य प्रकृतिः अस्ति अस्तु उत्तमम् इदानीं एतत् वयं पश्यामः अत्र धातुः अस्ति धातुः अस्ति इत्युक्ते पट् इति चिन्तयन्तु धातुः अस्ति by the usage of different kinds of pratyayas astu क्षम्यताम् the usage of different kinds of pratyayas any of these can be converted into any other इत्युक्ते एकनिमिषम् अहम् आङ्ग्लभाषायां प्रथमम् उदाहरणं वदामि वाच् इति चिन्तयतु टु वाच् टु सी तथा by using the pratyaya again full we can generate a word watchful by watchful atra kriyapadam asti watch is a kriyapadam but watchful is a namapadam it is an adjective तथा watchful iti स्वीकुर्मः तस्मात् नेस् इति प्रत्ययं योजयामः चेत् watchfulness तत् किं नौन् अस्ति तदपि नामपदमेव नामपदं परन्तु नौन् विशेष्यम् अस्ति अत्र विशेषणम् अस्ति अत्र watchful प्लस ली इति प्रत्ययं योजयामः चेत् watchfully अत्र किं भवति adverb क्रियाविशेषणम् इति वदामः सावधानं सावधानेन तथा watchfully अस्तु एतदपि नामपदं परन्तु संस्कृते इदानीं संस्कृते there are precisely defined pratyayas to convert in these kinds of operations but also convert to a dhatu and so on tat idanim vayam pashyamah but पट् इति धातुः अस्ति धातुना वयं कांश्चन प्रत्ययानि योजयामः चेत् प्रातिपदिकम् उत्पन्नः भवति धातुः धातुः प्लस कांश्चन प्रत्ययान् योजयामः चेत् प्रतिपदिकम् what is an example of such a pratyaya pat plus something patitavan किं पठितवत् इति प्रातिपदिकम् पठितः इति सर्वं पठित्वा किमपि भवतु एतत् सर्वं अस्तु पठितः मास्तु पठिता इति प्रातिपदिकं पठित्वा इति प्रातिपदिकं धातुना अत्र किं
एकम् उदाहरणमस्ति कृदन्त कृदन्तप्रत्ययाः कृदन्तप्रत्ययाः इत्युक्ते अत्र वाच् प्लस् ईडि वाच्ड् इति अस्ति अत्र पास्ट् टेन्स् अपि भवति पार्टिसिपल् फार्म् अपि भवति आङ्ग्लभाषायां द वाच्ड् फिल्म् तथा वयं वदामः किल पठितम् अथवा दृष्टं चलचित्रं तथा सो यू गेट पठितं पठित्वा पठितवत् these certain classes of pratyayas that are added directly to dhatu to get a pratipadikam are called kridanta pratyayaha. Idanim pratipadikam bhavati तस्मात् किमपि योज्यते चेत् पुनः प्रातिपदिकम् उत्पन्नं भवति एतस्य किम् उदाहरणम् अस्तु उदाहरणं रघु इति स्वीकुर्मः तस्मात् किमपि प्रत्ययेन राघवः राघव इति लभ्यते रघु इति प्रातिपदिकं राघव इत्यपि प्रातिपदिकं by some pratyaya which has a specific meaning अत्र अपत्यं descendant इति वदामः तस्य प्रत्ययेन अक् इति किमपि भवतु you get some another pratipadika te तद्धितान्तः तद्धित प्रत्ययाः इति उच्यन्ते तत् हित तद्धित प्रत्ययाः इति उच्यन्ते अस्तु अस्तु इदानीं धातुः किमपि प्रत्ययस्य योजनेन पुनः अन्यः धातुः उत्पन्नः भवति तस्य कः किम् उदाहरणं पट् इति स्वीकुर्मः what is another dhatu derived from pat पाठयति पाठी पाठी तस्मादेव रूपाणि पाठयति इति सर्वम् आगच्छति पाठयति इति सर्वम् एवमेव आगच्छन्ति एतस्य किम् उदाहरणं किं नाम तस्य नाम किं निच् धातुः निच् इति एकमेव उदाहरणं ददामि परन्तु अत्र बहवः प्रत्ययाः सन्ति यक् यक् इति किम् क्षम्यतां यक् इति न यक् यक् एव पाठी किल यक् अस्तु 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 पाठय अत्र वा निच् न अस्तु अहम् इदानीं स्मर्तुं न शक्नोमि कोऽपि जानाति वा निच् कासेटिव् तत् सत्यं परन्तु कः धातुः इति जानाति वा when you add niche to pat पाठय एव अय इति
एवं वा अस्तु अस्तु किमपि पाठय इति भवतु तत् अहं दृष्ट्वा वदामि परन्तु यङ् इति प्रत्ययेन पट् न एतत् पाठि एव क्षम्यतां पाठि एव धातुः पाठि प्लस् अति there are some more operations you need to do there, you will get patayati. Atra pat y iti pratipadikam dhatuhu labhyate. Tasya atmanepadarupam asti patyate. Evam. Yakiti karmani pratyasya upayoge. Yak pratyaha. Tatha itopi pratyaha santi. Yang sun yang lungi के बहवः प्रत्ययाः सन्ति येन यैः धातुना धातुः पुनः लभ्यते इति धातुः पुनः धातुः लभ्यते एक प्रश्नः महोदय प्रश्नः कः घनपाटी वेदं घनपाटी तत्र घनपाटी इस् अ नौन् और घनपाटी घनपाठिन् तस्य प्रथम एकवचनमस्ति पाठी एतत् क्षम्यतां पाठी दीर्घ इकारः एतस्य प्रत्ययस्य नाम तिन् इति एतद् कीदृशः प्रत्ययः इति वक्तुं शक्नोति वा भवती इस् इट् does it come under this or this or this? I thought it like प्रातिपदिकं ददाति प्रातिपदिकं न अहं पाठिन् इत्यस्मिन् विषये वदामि न तु पाठिन् पट् क्तिन् इति कृदन्तप्रत्ययः अत्र द्रष्टुं शक्नुमः तिन् इत्येव चिन्तयामि अथवा किमपि अन्यत् प्रत्ययः अस्ति निनि अस्तु निनि इति प्रत्ययः निनि they are all related pratyas क्तिन् निनि इति सर्वं पाठिन् you the remnant form is in eva whether it is manin or क्तिन् क्षम्यतां निनि एते सर्वे अपि कृदन्तप्रत्ययाः एव they are all कृदन्तप्रत्ययास् because you add them to a dhatu to get a pratipadikam इदानीम् अवशिष्टः बिन्दुः कः what is the leftover pratipadikam plus something will give dhatuः एतदेव अवशिष्यते धातुः प्रातिपदिकं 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 धातुः धातुः इदानीं प्रातिपदिकात् धातुः लभ्यते कः एतादृशः प्रत्ययः कोऽपि जानाति वा उदाहरणं किमपि Go ahead. न परन्तु सन् तनादि प्रत्ययः परन्तु धातुः न लभ्यते किल अस्तु इत्युक्ते धातुः प्लस् सन् विल् गिव् धातु लैक् कृ प्लस् सन् कृष्ण तथा किमपि अहं सम्यक् न जानामि परन्तु तथा भवति एतदपि एषः अपि धातुः एषः अपि धातुः अतः अत्र
अन्तर्भूतः भवति प्रातिपदिकात् धातुः From Rama Pratipadikam Ramate comes, huh? Just out of the blue I am saying. Sorry. Huh? Ramete iti Ramah. Uttama Uha, it is a good guess. Okay. Related, something similar. किन्तु प्रातिपदिकं पाठः अस्ति निच् प्रत्यय पाठयति न न न न न पठ धातोः निच् प्रत्ययेन पाठयति पाठि इति धातुः व्युत्पन्नः भवति अतः अत्र धातुः प्लस् निच् विल् गिव् धातुः नाट् प्रातिपदिकम् अस्तु अत्र शब्दं करोति शब्दायते तथा रूपाणि भवन्ति they are called nama dhatuh. Can think of it as a kind of a pratyaya. अथवा पुत्र काम्यते तथा तत्सर्वम् अग्रे वयं पश्यामः. There are ways of deriving. There is HV prayogam. Shvi. Chvi I think is slightly different. Chvi katham bhavati ityukte karoti. Ushni karoti. Tata Avushnam ushnam karoti, ushni karoti. That which was not. सम्यक् सम्यक् केचन सनादि प्रत्ययाः अपि प्रातिपदिकात् धातुम् उत्पादयन्ति. एवं वा? अस्तु अस्तु भवती एकम् उदाहरणं दातुं शक्नोति वा? अहं चित्रं दृष्टवती कः सः प्रत्ययः इति अहं न जानामि किन्तु सनादि प्रत्ययाः प्रातिपदिकात् धातुम् उत्पादयन्ति इति अहं जानामि. अस्तु अस्तु उत्तमम् उत्तमं भवती चित्रं दृष्टवती तत् चित्रम् अस्माकं गणे प्रेषयितुं शक्नोति वा सर्वेषाम्? आम् प्रेषयामि यदि लभ्यते. अस्तु इदानीं प्रेषयामि Zoom मध्ये एव प्रेषयामि. अस्तु धन्यवादः. अस्तु एवं प्रकारः भवन्ति. Now to note is very important. Prathamam bhasha asit. Anantaram eva vyakaranam. So first there is the language. Only after that comes the grammar. So the grammar Maharshina Paninina Pranitam Vyakaranam Bhashayaha Anantarameva Agachati. It is not like magically grammatical rules appeared to define a language. It is not like that. There is a big history of the usage of the language. Over the course of centuries, Bahavaha Vayyakaranaha Vyakaranam Rachitavantaha. The objective of the grammar was to be the most compact possible, with the least number of sutras that could explain all of these words. So this is a kind of a reverse engineering process. You try to define some terms and some processes by which you can derive the words in a minimum number of rules, using a minimum number of rules. So this dhatuhu, pratipadikam, all of this is purely grammatical. The bhasha did not start off being defined by, oh, there is a dhatu, there is a pratipadikam, nothing like that. Ataha eva पाणिनीयस्य व्याकरणस्य तस्मादपि केचन प्रयोगाः न गृहीताः. Some usages are not covered even by Paninian grammar.
तेषां नामानि तेषां शब्दानां नाम अस्ति आर्षप्रयोगः इति आर्ष इत्युक्ते ऋषीणां so those who came after Panini generally follow the Paninian grammar, but there are many instances of words where the word is not derivable by Paninian grammar and it is accepted as Arsha Prayoga. There are many examples of this. For example, usage of Karnebhi, Om Bhadram Karnebhi. Karnebhi is Karna will be Karnaihi, right? But it is Karnebhi because of only two. Arsha Prayoga. Uttama. अस्तु अत्र एतद् आर्षप्रयोगम् इति वदामः वा इति अहं न चिन्तयामि परन्तु कान्सेप्चुअली इट् इस् करेक्ट् वेदे एषः प्रयोगः अस्ति इन्फैक्ट् पाणिनि ग्रामर् does cover this form karnebihi it covers but there are many others it may not cover because when I asked my teacher, like the Vedic chanting teacher, they said it was Arsha Prayoga, so that's how I remember. But if there is derivation, then it would be nice to know. No, this is in the earliest verses this is the conjugation for what is now called Tritiya Vibhakti Bahuvachanam. Karnaihi iti vadamah tasmin samaye karnebihi. The pullinga shabda, right? Karnaha. So I was Samyak. This is with the limited knowledge I have. I don't know much more than that. No. Etat samyak eva, but this particular form happens to be covered by Panini in Panini grammar. Astu. भगवद्गीतायामपि आर्षप्रयोगाः बहवः दृष्टाः सन्ति वयं जयकुमार महोदयस्य कक्षायामपि कांश्चन दृष्टवन्तः तत्र आकाङ्क्षे इति किमपि आसीत् किल काङ्क्षति काङ्क्षे डिसैर् एवं कथमहम् अस्तु अत्र आकाङ्क्षे अत्र धातुः तु परस्मै एव परन्तु आत्मने तस्य प्रयोगः आर्षप्रयोगः तथा उच्यन्ते अस्तु एतावत् स्पष्टं वा प्रत्ययः इत्युक्ते किं what is the meaning of pratyaya you have now obtained a broad understanding iti manye prashnaः सन्ति चेत् कृपया पृच्छन्तु अस्तु प्रश्नाः न सन्ति एकः प्रश्नः धातु कथं प्रातिपदिकं भवति कृदन्तप्रत्ययः एव वा इति अहं चिन्तयामि आम् कृदन्तप्रत्ययानाम् उपयोगेन एव अहं चिन्तयामि I will confirm and tell. अस्तु महोदय अस्तु अन्तिमः विषयः अस्ति अस्तु आर्षप्रयोगः इति एकः विषयः अन्तिमः विषयः अस्ति पदम् इत्युक्ते वाक्ये यत् उपयुज्यते whatever can be used in a sentence is a padam. Now this prakriti, pratyaya, pratipadikam, dhatu, everything are steps to get to the padam, which is the form that is actually used in the word. So the way to get the padam, of course, padam is of two types. Sup अथवा ting. Sup इत्युक्ते नामपदम् इति स्थूलतया ग्रहीतुं
वक्तुं शक्नुमः क्रियापदम् सुप् अन्तः सुप् अन्तम् इत्युक्ते सुबन्तं तिङ् अन्तं पदम् वस्तुतः भवन्तः प्रायः जानीयुः एतत् सूत्रं सुप् तिङ् अन्तं पदम् सो पाणिनिः वदति महर्षि पाणिनिः वदति पदम् इत्युक्ते सुप् अन्तम् अथवा तिङ् अन्तम् इति सः वदति इट्स् अ डेफिनिशन् of course what is this sup and what is this thing ityukte अस्तु तत्र भवन्तः प्रायः पूर्वमेव जानन्ति So or just something like that will come. आम् आम् तस्य सूत्रस्य किं कथं अस्तु अहं दृष्ट्वा वदामि इदानीं न स्मरामि परन्तु यथा महोदया उक्तवती there is a set of pratyayas these pratyayas are added to atra pashyantu these pratyayas do not form padam nowhere you get a padam you can go between dhatuhu to pratipadikam and vice versa but you are not actually forming padam to form a padam dhatuhu you have to attach with a specific kind of set of pratyayas called ting nasti ting kriya padam pratipadikam sup namapadam अथवा सुबन्तं this is the vibhakti endings basically ramah ramau ramah tata su aujas amauchasiti iti agachati ting tipchaschi mipvasmas tata patati patatam patanti tata lakara rupani dhatuhu plus ting gives kriya padam pratipadikam plus sup gives namapadam etadapi मुख्यः एषः अपि मुख्यः अंशः अस्तु एतावत् प्रश्नाः सन्ति वा now the our focus in परिचय प्रवेश अपि इदानीमपि कृदन्त प्रत्ययः एव in the next level we will learn about tadita pratyayah nich pratyayah nama dhatuh iti sarvam parantu shiksha stare api kridanta pratyayeshu eva asmakam avadhanam even in so all of the pratyayas we have learnt astu all nasti parantu mostly whatever we have learnt like tumun etat sarvam tumun tutva lyat tavyat aniyar ekta tavatu एते सर्वे कृदन्त प्रत्ययाः सन्ति कृदन्त प्रत्ययाः लुट् प्रत्ययः किं लुट् प्रत्ययः उत्तमं ल्युट् प्रत्ययः उत्तमम् उत्तमं ल्युट् प्रत्ययः भवान् एव वदतु ल्युट् प्रत्ययः कः पठनं करोति पठति पठनं करोति लुट् प्रत्ययः इति अहं चिन्तयामि उत्तमम् पठनम् अस्तु पठन इति प्रातिपदिकं पठनं करोति तथा वयं वदामः किल सः प्रत्ययः ल्युट् प्रत्ययः तथा इतोपि सन्ति इतोपि कृदन्ताः सन्ति णुवुल्
नुवुल् प्रत्ययः अस्ति पट् घञ् घञ् पट् प्लस् नुवुल् पटक पट् क्षम्यतां पट् त्रिच् इति प्रत्ययः अस्ति पठिता पठितृ यः पठति सः पठकः यः पठति सः पठितः तत् पठिता यः नयति सः नेता तथा नेता इति त्रिच् प्रत्ययस्य उपयोगः एव तथा घञ् अस्तु एतत् कथम् अहम् अत्र लेखितुं न शक्नोमि परन्तु च च च च सः अस्तु अत्र घञ् पाठ वा अथवा पठ्ठ वा किमपि तथा रम् इदानीं रम् इति धातुः अस्ति राम इति शब्दः so using these kridantas we can derive a very large number of words that we already probably know but we may not recognize as kridantas rama ityapi kridantah eva Can you please tell the meaning of the words in English? Patana, Pataka, Patitri and Rama. atra Read Patan. अत्र अनिष्टः ध्वनिः आगच्छति कृपया म्यूट् कुर्वन्तु अथवा रीडर् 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 पुनः राम अस्तु so this is a context based derivation yoginah yasmin ramante iti ramah iti vadamah कथमहं वदामि अस्तु रमेते इति रामः अपि वदन्ति रमेते one who gladdens उत्तमम् पाठ लेसन् अथवा that which is read तथा भवति इतोपि प्रायः 40,100 कृत् प्रत्ययाः सन्ति इति अहं स्मरामि सम्यक् न जानामि more than 140 कृत् प्रत्ययाः I can confirm and tell with various meanings अस्तु इदानीं there is a relation between so because krit pratyayas are added to dhatus there is a relation between lakaras and kridantas so today we will see this and then we will finish atra samapayamah atra aham lakaranam namani likitavan भूतकाले अत्र त्रयः लकाराः सन्ति लिङ् लकारः अत्र अस्ति लिङ् अस्ति अत्र लोट् अत्रापि विधिः सम्भावना किम् आज्ञा प्रार्थना इच्छा आशीः आशीः आशीर्लिङ् तथा आशीर्लिङ् लिङ्गि अपि अस्ति लोटि अपि अस्ति they are related लट् वर्तमाने लृट् भविष्यति अत्र पश्यन्तु एते कालवाचकलकाराः भूतकालः वर्तमानकालः भविष्यत्कालः एते भाववाचकलकाराः
they do not indicate time, but they indicate the attitude or spirit of the mood iti vadamah. Astu, bhavantah prayah jananti. Idanim भूतकाले अस्तु लकाराणां विषये वयम् अग्रे पुनः प्रायः पठामः, परन्तु इदानीं भूतकालम् इति चिन्तयामः. भूतकालं दर्शयितुं कर्तरि कः कृदन्तप्रत्ययः भवति? युक्तवतु तवतु इक्त गत्यर्थे तथा अकर्मक. अपि इतोपि सन्ति वा? अस्तु, अस्माभिः एतावदेव पठितं, प्रायः अन्ये सन्ति, परन्तु इदानीम् एतत् पर्याप्तं. कर्मणि इत्युक्ते कर्म बोधयति, इट् डिस्क्रैब्स् द कर्म, तथा चिन्तयामः. तव्य तत्र कुत्र भवति, अन्तर्भवति? संभावना लिंग में विधिलिंग लोट अपि. So ling and lot in fact are used mostly interchangeably to indicate direction. करोतु तथा, अथवा कृपया करोतु प्रार्थना, अथवा इच्छा, सर्वे भवन्तु सुखिनः, मे एवरीवन बी हैप्पी, आशीः सुखिन ब्लेसिंग, सुखी भव तथा वदामः किल. तत्र भव इति लोट् लकारस्य आशीः इत्यस्मिन् अथवा शुभं भूयात् आशीर्लिङ्ग् इति अस्ति. विधिः कुर्यात्, एतत् कार्यं कुर्यात् तथा, इट् शुड् बी डन् तथा, यू हैव टू डू इट्. संभावना अपि पॉसिबिलिटी, सः आगच्छेत्, ही मे कम तथा. एतेषु सर्वेषु अर्थेषु तव्यतनीयर् इत्यनयोः अपि प्रयोगः अस्ति कर्मणि, in the karmani form. There is no correspondence for kartari, because usually when you talk about agnya prarthana, you talk about something that is to be done, not by who it is to be done. So atra kimapi nasti. Lat vartamane kopi janati va? Shatra. Shatre Shanachapi. अस्तु, भवन्तः एतत् न जानन्ति चेदपि चिन्ता नास्ति, अस्मिन् स्तरे एतत् पठामः. We will study शत्रे शानच्. कर्मणि शानच्. कर्मणि शानच् अपि वयम् एतस्मिन् स्तरे पठामः. So उदाहरणमस्ति, दूरदर्शनं पश्यन् बालकः खादति. इदानीं दूरदर्शनं दृष्टः बालकः खादति इत्युक्ते अस्तु, दृष्टः तथा मा तस्य दृष्टवान्, दूरदर्शनं दृष्टवान् बालकः खादति इत्युक्ते भूतकालं दर्शयति. बालकः ऑलरेडी एट, परन्तु दूरदर्शनं पश्यन् बालकः इत्युक्ते बालकः इस् करेंटली ईटिंग, watches television while eats while watching television. Eats while watching television. Very similar use to what we have seen. Saptasu lakareshu rupani santi. It describes the
बालकः इत्युक्ते कर्तरि कर्तरि यु केन् पश्यता बालकेन खाद्यते तथापि वक्तुं शक्नुमः सप्तसु विभक्तिषु रूपाणि भवन्ति एकः प्रश्नः त्वं गच्छ एतत् कर्तरि खलु त्वं गच्छ कर्तरि सम्यक् सो लोट् कर्तरि अपि अस्ति नो लकारेषु किमपि सर्वमपि अस्ति परन्तु अहं कृदन्तस्य प्रयोगस्य विषये वदामि there is no kridanta for saying this directly you can say tvaya gantavyam parantu tatra this is not describing the tvaya so it is like karmani evam this is the only way to say that past continuous is only iktavatu pratyaya past continuous न तद् अहम् अग्रिमायां कक्षायां वदामि कंटिन्यूअस् अत्र नोट करोमि ओके because present continuous is shatra pratyaya past continuous I was wondering तथा नास्ति अहं वक्ष्यामि I have noted definitely अग्रिमे वर्गे पश्यामि अस्तु लृट् कोऽपि जानाति वा भविष्यत् काले कृदन्त प्रत्ययः using which we can describe the doer of the action in the future the boy who will read the who will watch the television eats now तथा कथं वदामः कोऽपि जानाति वा अहं नाम न जानामि रूपं गमिष्यन् सम्यक् अत्र भविष्यत् इति पदमस्ति किल क्षम्यतां महोदय कोऽपि बालिका ध्वनि करोति भविष्यत् इति पदमस्ति किल so this is called shatri eva but bhavishyat kale the different form bhavishyat kale bhavishyat itself is a shatranta word bhavishyat ityukte bhavati tasya shatra bhavishyat rupam asti bhavishyat दूरदर्शनं पठिष्यन् बालकः खादति शाणच् प्रत्ययः अपि समानः एव दूरदर्शनं किम् एतदपि ईक्षते इति आत्मनेपदी धातुः अस्ति ईक्षमाणः बालकः खादति तथा भवति एतद् वयं I will tell you the relation between atmane and shatri shanacha as we go ahead अस्तु एतेन अद्य कक्षायाः समापनं कारयामः अद्य पठितेषु पाठेषु प्रश्नाः सन्ति वा सुलभमेव इति अहं चिन्तयामि इतोपि लकाराः सन्ति खलु दशलकाराः सन्ति खलु दशलकाराः सन्ति इतोपि लेट् लकारः अस्ति 1 2 3 4 5 6 7 8 इतोपि एकं लुट् अत्र लिट् अत्र अन्तर्भवति भूतकाले लुट् अपि भविष्यत्काले एव there are differences तत् वयम् अग्रे पश्यामः इदानीम् एतत् मास्तु किमपि वेदे उपयुज्यते खलु किं वदति
लेट् लकारः वेदेषु इदानीं धियो यो नः प्रचोदयात् तत्र प्रचोदयात् इति अष्टाध्यायी.com इत्यत्र वयम् अन्वेषणं कुर्मः चेत् न लभ्यते. किमर्थं न लभ्यते? लेट् लकाररूपं. परन्तु लेट् लकाररूपाणि they are not given in classical संस्कृतम्, अतः नास्ति. परन्तु अर्थः तु प्रायः समानः एव. Slight differences, परन्तु ling, lot, let, they belong to the same class of bhava vachaka lakaraha. पाणिनि महर्षिणा कृतः वा लेट् अपि? आमामां तस्यैव नाम तेन एव नाम दत्तं लेट् इति. लिङ्गर्थे लेट् इति. He only defines late. अस्तु. अत्र लृङ् अपि अस्ति खलु? क्षम्यतां. लृङ् इति somewhat specialized. तत् वस्तुतः अत्र न भवति. You can think of it as some kind of conditional future tense. अथवा conditional past tense अपि चिन्तयितुं शक्नुमः. परन्तु you cannot express that using kridanta. लृङ् लकारः नास्ति अत्र. अस्तु. प्रश्न अनुराधा महोदय, भवती किमपि उक्तवती आसीत्? No, I only wanted to say I have no questions as of now. I have to watch the video again to understand everything. But I learned a lot of things today. Thank you so much for that. अस्तु, उत्तमम् उत्तमम्. अत्र the main things are the concept of prakriti pratyaya. The prakriti pratyaya, prakriti dvidha bhavati. अत्र अहं बोल्ड करोमि, यत् मुख्यम् अत्र बोल्ड करोमि, भवन्तः द्रष्टुं शक्नुवन्ति. अत्र एतद् by using different kinds of pratyayas you can get from dhatu to pratipadikam and vice versa. By using the thing sup pratyayas you can get the padam. Padam is either sup or thing. Apicha ete we will be reading about kridanta pratyayaha, and these are the important kridanta pratyayaha that express the meaning of the various lakaraha. These are the important concepts. Vayam etadeva prathame bhage etadeva punah punah patamaha. अतः चिन्ता मास्तु. वीडियो मध्ये पाठितः अध्यापकस्य नाम किम्? सौम्या इति व्योमा लैब्स्. अत्र वस्तुतः अहम् एकम् इदानीं कोर्स् भवान् अत्र सौम्या कृष्णपुर I think. आमाम्, सा एव. सा बहु सम्यक्तया पाठयति. तस्याः बहवः अत्र पाठ्यक्रमाः सन्ति. Many courses on this site are there. So many courses. You can go through many. The kridantas are particularly useful for us. There is even a shiksha course. अत्र अहं दर्शयामि. शिक्षा निमित्तम् एकं कोर्स् अस्ति. थर्ड लेवल ऑफ संस्कृत भारती. अत्र सा एव पाठयति. There are lots of lessons. बहु उत्तमतया सा स्पष्टतया सर्वं पाठयति. I have taken slides from her also, and some of the homeworks we will do in the coming classes are from her lessons only. Bhavantah api drashtum shaknuvanti. There are a series of I think 20. We can see it on the YouTube.
We can search for it and find it. Kim karaniyam ityukte, you have to create an account on this site, log in, and then take this course. So I have taken it. So if you haven't taken it, you will see a subscribe now button. You click that, you will get access to all of the lessons. Atra link to YouTube video asti. Tatra gatva atra YouTube द्रष्टुं शक्नुमः. द्रष्टुं शक्नुमः. अस्तु, एतेन कक्षां समापयामः. अहं मङ्गलश्लोकं वदामि, ततः परं प्रश्नाः सन्ति चेत् कृपया पृच्छन्तु. ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते. ॐ शान्ति शान्ति शान्तिः. हरिः ओम श्रीगुरुभ्यो नमः. हरिः ओम. अस्तु, धन्यवादाः. धन्यवादः. धन्यवादः. नमस्कारः. धन्यवादः महोदय. Question? धन्यवादाः. नमस्कारः. मोहिनी महोदय, भवत्याः प्रश्नः. For this, so do we have to be a member for this, or is there any other procedure? We just go to the site and then become a member or something? Is that like, how do we? You sign up. I mean, all of this is publicly available. You just have to sign up, create an account, and then take this course. Okay. अहम् एतस्य लिंक अपि गणे प्रेषयामि. So Thank you can. you. Thank you. Mahoday, I have a problem over here. Can I ask about it? एक निमिषम्. Is it about the course or something else? Course only. अस्तु, कृपया पृच्छतु. No, because see, I have not been able to attend all the classes because I've got eye problems. So whenever I'm not able to manage, I can't attend. So how do I access the previous class? Is it possible? Is it put up anywhere? Any link is there? This is missed for me because last time I know I didn't attend. I think the time before last one I didn't attend. Today's class was very interesting, but now I would like to see it again. Is it possible? How do I do that? YouTube मध्ये मालती इति प्लेलिस्ट् अस्ति. प्लेलिस्ट् अस्माकं वाट्साप् गणस्य विवरणे अस्ति इति अहं चिन्तयामि. एकनिमिषम्. आम्, रेकार्डेड क्लासेस तस्य YouTube link अपि अस्ति. You click that link in the group description. You can you will come to this page, and depending on which class you want to see, you can see. Okay. Thank you. That's what I wanted to know. And then there is another thing about homework. Do you access the homework from somewhere, or is it given in the WhatsApp group? That's it. And how do we submit? You can. It's given in the WhatsApp group for now. You can submit in the WhatsApp group. You can just take a photo or record your answer and send it in the WhatsApp group. Okay. Now, Mati, which I'm not able to solve. That's why I'm not sending anything. Chinta nasti. But you can see the homework on the WhatsApp group, right? Yeah. Uttama. You even if you just look at the homework of others, it will be very educational. And the questions. I'm not able to read in the mobile. It's too small. And if I enlarge it and read, I have to keep pushing it this side. That's it. Then I get giddy. Tarihi kim karaniyam. If you have a desktop or a bigger screen, what you can do is in the group description there is a link to class notes. There's a link to class notes. Okay. This is the link. Ask Maalatee one. Atra gatva
I put the homework here also. I put the lessons and the details of the homework here. If you atra pashyatu griha karyam iti aham atrapi stapayami, you can look here and then you can reply in the group. Okay. Astu va? Okay, I'll go to that and I'll see. Astu. Yeah. Thank you. Uttama. Shubhadinam. I don't know Shubhadinam. for Ratri or Shubhadinam. Shubhadinam. Astu. Dhanyavadah. Dhanyavadah. अस्तु मुद्रणस्य स्थगनं करोमि तर्हि